अष्टविंशः सर्गः। प्रावृड्जृम्भणं स तथा वालिनं हत्वा सुग्रीवम् अभिषिच्यत वसन्माल्यवतः पृष्ठे रामो लक्ष्मणमब्रवीत् अयं स कालः सम्प्राप्तः समयोऽद्य जलागमः सम्पश्यत्वं नाभो मेघैः संवृतं गिरिसन्निभैः नवमासधृतं गर्भं भास्करस्य गभस्तिभिः पीत्वा रसं समुद्राणां द्यौः प्रसूते रसायनं शाक्यमम्बरमारुह्य मेघसोपानपङ्क्तिभिः कूटार्जुनमालाभिरलङ्कर्तुं दिवाकरः सन्ध्यारागोत्थितैस्ताम्रैरन्तेष्वधिकपाण्डरैः स्निग्धैरभ्रपटश्चैदैर्बद्धव्रणमिवाम्बरं मन्दमारुतनिःश्वासं सन्ध्याचन्दनरञ्जितम् आपाण्डो जलदं भाति कामातुरमिवाम्बरम् एषा धर्मपरिक्लिष्टा नववारिपरिप्लुता सीते वै शोकसन्तप्ता महीभाष्वं विमुञ्चति महोदरविनिर्मुक्ताः कल्हारसुखशीतलाः शक्यमञ्जलिभिः पातुं वाताः केतकगन्धिनः एषः फुल्लार्जुनः शैलः केतकैरधिवासितः सुग्रीव इव शान्तारिर्धाराभिरभिषिच्यते मेघकृष्णाजिनधरा धारा यज्ञोपजीविनः मारुता पूरितगुहाः प्राधिता इव पर्वता काशाभिरिव हेमैभिर्विद्युद्भिरभिताडितम् अन्तस्तनीतनिर्घोषं सवेद नमिवाम्बरं नीलमेघश्रिता विद्युत् स्फुरन्ति प्रतिभाति मे स्फुरन्ति रावणस्याङ्के वैदेहीव तपस्विनी इमास्ता मन्मथवतां हिताः प्रतिहता दिशः अनुलिप्ता इव घनैर्नष्टग्रहनिशाकराः क्वचिद् बाष्पाभिसमृद्धान् बाष्पगमसमुत्सुकान् कूटजान् पश्य सौमित्रे पुष्पितान् गिरिसानुषो मम शोकाभिभूतस्य कामसन्दीपनां स्थितान् रजः प्रशान्तं सहिमोद्यवायुः निधाघदोषप्रसरा प्रशान्ताः स्थिता हि यात्रा वसुधादिपानां प्रवासिनो यान्ति नराः स्वदेशान् सम्प्रस्थिता मानववासलुब्धाः प्रियान्विताः सम्प्रति चाक्रवाकाः अभीक्ष्णवर्षोदकवीक्षतेषु यानानि मार्गेषु न सम्पतन्ति क्वचित् प्रकाशं क्वचिदप्रकाशं नभः प्रकीर्णाम्बुधरं विभाति क्वचित् क्वचित् पर्वतसन्निरुद्धं रूपं यथा शान्तमहार्णवस्य व्यामिश्रितं जकदम्बपुष्पैर्नवञ्जलं पर्वतधातुताम्रं मयूरकेकाभिरनुप्रयातं शैलापगाः शीघ्रतरं वहन्ति रसाकुलं षट्पदसन्निकाशं प्रयुज्यते जम्बुफलं प्रकामम् अनेकवर्णं पवनावधूतं भूमौ पतत्याम्रफलं विपक्वं विद्युत्पताकाः सबलाकमालाः शैलेन्द्रकूटाकृतिसन्निकाशाः गर्जन्ति मेघा समुदीर्णनादा मत्ता गजेन्द्रा इव संयुगस्थाः वर्षोदकाप्ययितशाद्वलानि प्रवृत्तनृत्योत्सवबर्हिणानि वनानि निर्वृत्ता वलाहकानि पश्यापराह्नेष्वधिकं विभान्ति समुद्वहन्तः सलिलापितारं बलाकिनो वारिधरा नदन्तः महत्सु शृङ्गेषु महीधराणां विश्रम्य विश्रम्य पुनः प्रयान्ति मेघाभिकामा परिसम्पतन्ति सम्मोदिता भाति बलाकपङ्क्तिः वातावधूता वरपौण्डरीकी लम्बेव माला रचिताम्बरस्य बालेन्द्रगोपान्तरचित्रितेन विभाति भूमिर्नवशाद्वलेन गात्रानुवृत्तेन शुकप्रभेन नारीवलोकोक्षितकम्बलेन निद्राशनैः केशवमभ्युपैति दुतं नदीसागरमभ्युपैति रट्टाबलाका घनमभ्युपैति कान्ता सकामा प्रियमभ्युपैति जाता वनान्ता शेखी सम्प्रनृत्ता जाता कदम्बाः सकदम्बशाखाः जाता वृषागोषु समानकामा जाता मही सस्वयनाभिरामा वहन्ति वर्षन्ति नदन्ति भान्ति ध्यायन्ति नृत्यन्ति समाश्रयन्ति नद्यो घनामत्तगजा वनान्ताः प्रियाविहीना शिखिनः प्लवङ्गाः प्रहर्षिताः केतकपुष्पगन्धमाघ्रायरिष्ठा वननिर्झरेषु प्रपातशब्दादिकुलिता गजेन्द्राः सार्धं मयूरैः समदा नदन्ति धारानिपातैरभिहन्यमानाः कदम्बरशाकासो विलम्बमानाः क्षणार्जितं पुष्परसावगाढं शनैर्मदं षट्चरणास्तिजन्ति अङ्गारचूर्णैः करसन्निकाशैः फलैः सम्पूर्त्य
तरसैः समृद्धैः जम्बूद्रुमाणां प्रतिभान्ति शाखा निलीयमाना इव षट्पदौघैः तडित्पताकाभिरलङ्कृतानामुदीर्णगम्भीरमहारवाणां विभान्ति रूपाणि वलाहकानां रणोद्यतानामिव वारणानां मार्गानुगः शैलवनानुसारी सम्पस्थितो मेघरवं निशम्य युद्धाभिकामः प्रतिनागशङ्की मत्तो गजेन्द्रः प्रतिसन्निवृत्तः क्वचित् प्रगीता इव षट्पदौघैः क्वचित् प्रनृत्ता इव नीलकण्ठैः क्वचित् प्रमत्ता इव वारणेन्द्रैर्विभान्त्यनेका श्रीणो वनान्ताः कदम्बसज्जार्जुनकन्दलाढ्या वनान्तभूमिर्नरवारिपूर्णा मयूरमत्ताभिरुतप्रणृत्तैरापानभूमिप्रतिमा विभाति मुक्ता सकाशं सलिलं पदद्वै सुनिर्मलं पत्रपुटेषु लग्नं हृट्टा विवर्णच्छदना विहङ्गा सुरेन्द्रदत्तं त्रिषिताः पिबन्ति षट्पदतन्त्री मधुराभिधानं प्लवङ्गमोदीरितकण्ठताळम् आविष्कृतं मेघमृदङ्गनादैर्वनेषु सङ्गीतमिव प्रवृत्तं क्वचित् प्रणृत्तैः क्वचिदुन्नतद्भिः क्वचित् वृक्षाग्रनिष्पन्नकायैः व्यालम्बब्रह्मार्भरणैर्मयूरैर्वनेषु सङ्गीतमिव प्रवृत्तं स्वनैर्घनानां प्लवगाः प्रबुद्धाः विहाय निद्रां चिरसन्निरुद्धामनेकरूपाकृतिवर्णनादा नवाम्बुधाराभिहता नदन्ति नद्यः समुद्वाहिता चक्रवाकास्तटाकानि शीर्णान्यपवाहयित्वा दृप्ता नवप्राभृतपूर्णभोगा द्रुतं स्वभर्तारमुपोपयान्ति नीलेषु नीलाः प्रविभान्ति सक्ता मेघेषु मेघा नववारिपूर्णाः दवाग्निदग्धेषु दवाग्निदग्धाः शैलेन्द्रशैला इव बद्धमूला प्रहट्टसन्नादितबर्हिणानि शाद्वलानि चरन्ति नीपार्जुनवासितानि गजाः सुरम्याणि वनान्तराणि नवाम्बुधारा हतकेसराणि धृतं परिष्वज्य सरोरुहाणि कदम्बपुष्पाणि सकेसराणि वनानि रट्टा भ्रमराः पतन्ति पता गजेन्द्रा मुदिता गवेन्द्रः वनेषु विश्रान्ततरा मृगेन्द्राः रम्या नगेन्द्रा निभृता नरेन्द्राः प्रक्रीडितो वारिधरे सुरेन्द्रः मेघासमुद्धूतसमुद्रनाथा महाजलौघैर्गगनावलम्बाः नतीस्तडाकानि सरांसि वापीर्महीञ्च कृत्स्नामपवाहयन्ति वर्षप्रवेगा विपुलाः पतन्ति प्रवान्ति वाताः समुदीर्णघोषाः प्राणष्टकूला प्रवहन्ति शीघ्रं नद्यो जलैर्विप्रतिपन्नमार्गाः नरेन्द्रा इव पर्वतेन्द्राः सुरेन्द्रदत्तैः पवनोपनीतैः घनाम्बुकुम्भैरभिषिच्यमाना रूपं श्रियं स्वामिव दर्शयन्ति घनोपगूढं गगनं सतारं न भास्करो दर्शनमभ्युपैति नवैर्जलौघैर्धरणी वितृप्ता तमो विलिप्ता न दिशः प्रकाशाः महान्ति कूटानि महीधराणां धाराभिधौतान्यधिकं विभान्ति महाप्रमाणैर्विपुलैः प्रभातैर्मुक्ता कलापैरिव लम्बमानैः शैलोपसस्खलितमानवेगाः शैलोत्तमानां विपुला प्रपाताः गुहासु सन्नादिता बर्हिणासु हारा विशीर्यन्त इवाभिभान्ति शीघ्रप्रवेगा विपुला प्रपाता निर्धोतशृङ्गोत्पतला गिरीणां मुक्ताकला प्रतिमाः पतन्तो महागुहोत्सङ्गतलैर्ध्रियन्ते सुरतामर्दविच्छिन्नाः स्वर्गस्त्रीहारमौक्तिकाः पतन्ति वाकुलादिक्षु तोयधारा समन्ततः निलीयमानैर्विहगैर्निमीलद्भिश्च पङ्कजैः विकसन्त्या च मालत्या गतोस्तं ज्ञायते रविः वृता यात्रा नरेन्द्राणां सेना प्रतिनिवर्तते वैराणी चैव मार्गाश्च सल्लेन समेकृताः मासी प्रोट्ठपदे ब्रह्म ब्राह्मणानामधीयताम् अयमध्याय समयः सामगानमुपासितः निवृत्तकामार्यतनो नूनं सञ्चितसञ्चयः आषाढीमभ्युपगतो भरतः कोसलाधिपः नूनमापूर्यमाणायाः सरव्या वर्धते रयः मां समीक्षा समायान्तमयोध्याया इव स्वनः इमा स्फीतगुणाः सर्वाः सुग्रीवः सुखमश्नुते विजितारिः सदाराश्च राज्ये महति च स्थितः अहं तु ऋतदारश्च राज्याच्च महतश्च्युतः
नदीकूलमिव क्लिन्नमवसीदामि लक्ष्मण शोकश्च मम विस्तीर्णो वर्षाश्च वृषदुर्गमाः रावणश्च महान् शत्रुः अपारं प्रतिभाति मे आप्यत्राञ्चैव दृष्ट्वेमां मार्गांश्च वृषदुर्गमान् प्रणते चैव सुग्रीवेन मया किञ्चिदीरितम् अपि चातिपरिक्लिष्टं चिराद्दारैः समागतम् आत्मकार्यकरीयस्त्वाद्वक्तुं नोच्चामि वानरम् स्वयमेव हि विश्रम्य ज्ञात्वा कालमुपागतम् उपकारं च सुग्रीवो वेत्सते नात्र संशयः तस्मात् कालप्रतीक्षोऽहं स्थितोऽस्मि शुभलक्षणः सुग्रीवस्य नदीनां च प्रसादमनुपालयन् उपकारेण वीरो हि प्रतिकारेण युज्यते अकृतज्ञप्रतिकृतो हन्ति सत्त्ववतां मनः तेनैव मुक्तः प्रणिधाय लक्ष्मणः कृताञ्जलिस्तत् प्रतिपूज्य भाषितम् उवाच रामं स्वाभिरामदर्शनं प्रदर्शयन् दर्शनमात्मनः शुभम् यथोत्तमे तत्तव सर्वमीप्सितं नरेन्द्रकर्ता न चिराद्धरीश्वरः शरत्प्रतीक्षः क्षमतामिमं भवान् जलप्रपातं रिपुनिग्रहे धृतः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे प्रावृडुजृम्भणं नाम अष्टविंशः सर्गः जानकीकान्तस्मरणं जय जय राम राम।